अथ श्रीमल्लारी लघु कवचम। पार्वती उवाच तदहं श्रोतुमिच्छामि कवचं सर्वसिद्धिदं कथयस्व प्रसादेन यद्यस्ति मयि ते दया। ईश्वर उवाच शृणु देवी महागौप्यं मल्लारेः कवचं शुभं प्रीता वक्ष्यामि देवेशि कस्यचिन्मा प्रकाशय। ॐ शिखां मे प्रणवः पायात् उद्गीतः पातु मे शिरः नेत्रे मे मणिहन्ताव्यात् भूमध्यं भुवनेश्वरः नासिकां देवदेवादिः मुखं पायात् त्रिशूलभृत् कण्ठदेशं नीलकण्ठः स्कन्धौ मे पार्वतीपतिः बाहू मे खड्गराजोऽव्यात् हस्तौ पातु हरो मम कराङ्गुलीश्चङ्करोऽव्यात् हृदयं चन्द्रशेखरः पिनाकी जठरं पातु नाभिं मे वतु धूर्जटिः कुक्षिं रक्षेन्महादेवः कटिं मे शैलजापतिः ऊरु मे त्र्यम्बकः पातु कृत्तिवासास्तु जानुनी जङ्घे महेश्वरो रक्षेत् गुल्फौ मे मालसापतिः ईशानश्चरणौ रक्षेत् कवचं सर्वतोवत् मुनीनां सप्तकोटीनां वरदं भक्तवत्सलं दुष्टमर्दनदेवेशं वन्देऽहं मानसापतिम् अनुग्रहाय भक्तानां मणिचूडगिरिस्थितं प्रसन्नवदनं देवं वन्देऽहं मल्लवैरिणं सर्वदेवमयं शान्तं कौमारं करुणाकरम् आदिरुद्रं महादेवं वन्देऽहं सात्विकप्रियं भुक्तिमुक्तिप्रदं देवं सर्वाभरणभूषितं सूर्यकोटिप्रतीकाशं वन्देऽहं असुरान्तकम् आदिदेवमजं देवं मल्लारिं परमेश्वरं विश्वरूपं विरूपाक्षं वन्देऽहं भक्तवत्सलं श्रीमल्लारे महादेव पाहि मां करुणाकर सर्वसिद्धिप्रदाता त्वं श्रीमन्मार्तण्डभैरव निरन्तरायञ्च निरन्तरायं निरन्तरायं कुरु मे प्रसादं निरन्तरायञ्च निरन्तरायं निरन्तरायं कुरु मे महेश इति सम्प्रार्थ्य देवेशं माहात्म्यादि ततः पठेत् सर्वबाधा विनिर्मुक्तो जपात् सिद्ध्यति सोचिरात् इदं पठति यो भक्त्या मल्लारेः प्रीतिकारकं स्तोत्रं सर्वाभीष्टकरं करस्ताः सर्वसिद्धयः वने रणे महाघोरे राजचोरभयेषु च ग्रहपीडासु रोगेषु पठेत् सर्वभयापहम् शाकिनी डाकिनी भूत पिशाचाश्चोरराक्षसाः कवचस्यास्य पाठेन न भयं तत्र कुर्वते इदं कवचमज्ञात्वा मल्लारेः प्रीतिकारकं यद्यत् पूजादिकं कर्म तत्सर्वं निष्फलं भवेत् इति श्रीमल्लारि लघुकवचं सम्पूर्णम्। जय मल्लारि जय मल्लारि जय जय मल्लारि। आमचे चॅनल प्रोत्साहित करा, लाईक करा, शेअर करा आणि सबस्क्राइब करा 7crbhakti.com। जय मल्हार जय मल्हार जय जय मल्हार।